तावत् भाषा प्रभा त्रयोदश कलापस्य द्वार प्रवेशनं लब्धुम् अवसरो यम् हे सौदा इदानीं भाषा प्रभा त्रयोदश कलापः सहुर पाठक लोकालिंगनार्थम् अत्र प्राप्नोति इयं सुरभानि संसत्त्वादृशीं परिषतिं संलक्ष्य एवं चिन्तयति कविः करोति पद्यानि लालयत्युत्तमो जनः तरुः प्रसूते पुष्पाणि मरुद्वाति सौरभम् सुरभानि संसदे शास्त्रीय प्रकाशनයක් දැන් ඉදිරිපත් කළා තියෙනවා භාෂා ප්‍රභා නමින් ගහට පුළුවන්